अथ ऋग्वेदे चतुर्थाष्टके द्वितीयोऽध्यायः। ॐ महिमहे तवसे दीध्येन्द्रनिन्द्रायेत्था तवसे अतौ यान् यो अस्मै सुमतिं वाजसातौ स्तुतो जने समर्यश्चिकेत सत्त्वन्न इन्द्रधियसानो अर्कैर्हरीणां वृषन्योक्त्रमश्रेः या इत्थामघवन्ननुजोषं वक्षो अभिप्रार्यः सक्षिजनान् न ते त इन्द्राभ्या अस्मदृष्वायुक्तासो अब्रह्मता यदसन् तिष्ठा रथमधितं वज्रहस्ता रश्मिन् देवयमसे स्वश्वाः पुरो यत्त इन्द्रसंयुक्था गवे चकर्थोर्वरासु युध्यन् ततक्षे सूर्याय चिदोकसि स्वे वृषा समत्सु दासस्य नामचित् वयन्ते त इन्द्रये च नरः शर्धो जज्ञाना जाताश्च रथाः आस्माञ्जगम्यादहि सुष्मसत्त्वा भगो न हव्यः प्रभृथेषु चारुः वृक्षेण्यमिन्द्रत्वे ह्योजो नृम्णानि च नृतमानो अमर्तः स न एनीं वसवानो रयिन्दाः प्रार्यस्तु सेतुविमघस्य दानम् एवा न इन्द्रोतिभिरवपाहि गृणतः शूरकारून् उत त्वचन्ददतो वाजसातौ पिप्रीहि मध्वः सुषुतस्य चारोः उतत्ये मा पौरुकुत्स्यस्य सूरेस्त्रसदस्योर्हिरण्योरराणाः वहन्तु मादशस्येतासो अस्य कैरीक्षितस्य क्रतुभिर्नुसश्चे उतत्ये मा मारुताश्वस्य शोणाः क्रत्वा मघासो विदथस्य रातौ सहस्रावेच्यवता नो ददान आलोकमर्यो वपुषेनार्चत् उतत्ये माध्वन्यस्य दुष्टाः लक्ष्मण्यस्य सुरुचो यतानाः मह्नारायः संवरणस्य ऋषेर्व्रजन्नगावः प्रयता अपिग्मन् अजातशत्रुमजरा स्वर्वत्यनुस्वधामितादस्ममीयते सुनोतनपचत ब्रह्मवाहसे पुरुष्टुताय प्रतरम् दधातन आयः सोमेन जठरमपि प्रतामन्दतमघवामध्वो अन्धसः यदि मृगाय हन्तवे महावधः सहस्रभृष्टिमुशनावधं यमत् यो अस्मै घ्रंस उत वाय ऊधनि सोमम् सुनोति भवति द्युमाम् अपापशक्रस्ततनुष्टिमोहति तनोषु ब्रह्मघवायः कवासखः यस्यावधेत्पितरं यस्य मातरं यस्य शक्रो भ्रातरन्नात ईशते वेतीद्वस्य प्रयतायतं करो न किल्बिषादीशते वस्व आकरः न पञ्चभिर्दशभिर्वष्ट्यारभन्नासुन्वता सचते पुष्यता च न जिनाति वेदमुया हन्ति बाधुनिरादे भजति गोमतिं व्रजे वित्वक्षणः समृतौ चक्रमासजो सुन्वतो विषुणः सुन्वतो वृधः इन्द्रो विश्वस्य दमिता विभीषणो यथा वशन्मयति दासवार्याः समीं पणे रजति भोजनं मुषे विदाशुषे भजति सूनरं वसु दुर्गे च न ध्रियते विश्व आपुरुजनो यो अस्य तविषीमचुक्रुधत् संयज्जनौ सुधनौ विश्वशर्धसावभेदिन्द्रो मघवागोषु शुभ्रिषु युजं ह्या अन्यमकृतप्रवेपन्युधीं गव्यं सृजते सत्त्वभिर्धुनीः सहस्रसामाग्निवेशिं शत्रिमग्न उपमां केतुमर्यः तस्मा आपः संयतः पीपयन्त तस्मिन् क्षत्रममवत्वेषमस्तु यस्ते साधिष्ठो वस इन्द्रक्रतुष्टमाभर अस्मभ्यन्तर्षडी स हंसस्निं वाजेषु दुष्टरम् यदिन्द्रते चतस्रो यच्छोरसन्ति तिस्रः यद्वा पञ्चक्षितीनामवस्तत्सु न आभर आते वो वरेण्यं वृषन्तमस्य होमहे वृषज्योतिर्हि जज्ञिष आभोभिरिन्द्रतुर्वणीः वृषाह्यसि राधसे जज्ञिषे वृष्णितेशवाः स्वक्षत्रन्ते दृशन्मनः सत्राहमिन्द्रपौंस्यम्। त्वम् तमिन्द्रमर्त्यममित्रयन्तमद्रिवः सर्वरथाशतक्रतो नियाहि शवसस्पते। त्वाविद्वृत्रहन्तमजनासो वृक्तबर्हिषः उग्रम् पूर्वेषु पूर्व्यम् हवन्ते वाजसातये। अस्माकमिन्द्रदुष्टरम् पुरो यावानमाजिषु स यावानन्धने धने वाजयन्तमवारथम्। अस्माकमिन्द्रे हि नो रथमवापुरन्ध्या वयम् शविष्ठवार्यम् दिविश्रवो दधीमहि दिवि स्तोमम् मनामहे। स आगमदिन्द्रो यो वसूनाञ्चिके तद्दातुम् दामनोरयीणाम् धन्वचरो नवंसकस्तृषाणश्च कमानः पिबतु दुग्धमंशुम्। आते हनो हरिवः शूरशिप्रेरुहत्सोमो न पर्वतस्य पृष्ठे अनुत्वा राजन्नर्वतो न हिन्वन् गीर्भिर्मदेम पुरुहूत विश्वे। चक्रन्न वृत्तम् पुरुहूत वेपते मनोभिया मे अमतेरिदद्रिवः। रथादधिद्वाजरिता सदा वृथकुविन्नुस्तोषन्नघवन् पुरोवसुः। एष ग्रावे एव जरितात इन्द्रेयर्तिवाचम् बृहदाशुषाणः। प्रसव्येन मघवन्यंसि राजः प्रदक्षिणिद्धरिवो मा विवेनः। वृषा त्वा वृषणम् वर्धतुद्यौर्वृषा वृषभ्याम् वहसे हरिभ्याम्। स नो वृषा वृषरथः सुषिप्रवृषक्रतो वृषा वज्रिन्भरेधाः। यो रोहितौ वाजिनौ वाजिनीवान् त्रिभिः शतैः स च मानावदिष्ट। यो ने समस्मै क्षितयो नमन्ताम् श्रुतरथाय मरुतो दुवोया। सम्भानुना यतते सूर्यस्याजुह्वा नो घृतपृष्ठस्वञ्चाः। तस्मा अमृध्रा उषसो व्युच्छान्य इन्द्राय सुनभामेत्याह। समिद्धाग्निर्वनवत्स्तीर्णबर्हिर्युक्तग्रावासुतसोमो जराते। ग्रावाणो यस्ये शिरम् वदन्ति यदध्वर्युर्हविषावसिन्धुम्। वधूरियम् पतिमिच्छन्त्येति य ईम् वहाते महिषीमिशिराम्। आस्य श्रवस्याद्रथ आच घोषात् पुरो सहस्रा परिवर्तयाते। न स राजा व्यथते यस्मिन्निन्द्रस्तीव्रम् सोमम् पिबति गोसखायम्। आसत्त्वनैरजति हन्ति वृत्रम् क्षेति क्षितेः सुभगो नाम पुष्यन्। पुष्यात् क्षेमे अभियोगे भवात्युभे वृतौ संयति सञ्जयाति। प्रियः सूर्ये प्रियो अग्ना भवाति य इन्द्राय सुतसोमो ददाशत्। पुरोष्ट इन्द्रराधसो बिभ्रीरातिः शतक्रतो। अधा नो विश्वचर्षणे द्युम्नासु क्षत्रमंहय। यदीमिन्द्रश्रवाय्यमिषम् च विष्ठदधिषे पप्रथे दीर्घश्रुत्तमम् हिरण्यवर्णदुष्टरम्। शुष्मासो ये ते अद्रिवो मेहना केतसापाः। उभा देवावभिष्टये दिवश्चग्मश्च राजथः। उतो नो अस्य कस्यचिद्दक्षस्य तव वृत्रहन्। अस्मभ्यम् नृम्णमाभरास्मभ्यम् नृमणस्य से। नूत आभिरभिष्टिभिस्तव शर्मम् शतक्रतो। इन्द्रस्यामसु गोपाः शूरस्यामसु गोपाः। यदिन्द्रचित्रमेहनास्त्रित्वादातमद्रिवः। राधस्तन्नो विदद्वस उभया हस्त्याभर। यन्मन्यसे वरेण्यमिन्द्रद्युक्षम् तदाभर। विद्यामतस्य ते वयमकोपारस्य दापने। यत्ते दित्सु प्रराध्यम् मनो अस्ति श्रुतम् बृहत्। तेन दृढाचिदद्रिव आवाजम् दर्शि सातये। अम्भिष्ठम् वो मघोनाम् राजानम् चर्षणीनाम्। इन्द्रमुपप्रशस्तये पूर्वेभिर्जुजुषे गिराः। अस्मा इत्काव्यम् वच उक्थमिन्द्राय शंस्यम्। तस्मा उब्रह्मवाहसे गिरो वर्धन्त्यत्र योगिनः शुम्भन्त्यत्रयः। आयाह्यद्रिभिः सुतम् सोमम् सोमपते पिब। वृषन्निन्द्रवृषभिर्वृत्रहन्तम। वृषाग्रावा वृषा मदो वृषा सोमो अयम् सुतः। वृषन्निन्द्रवृषभिर्वृत्रहन्तम। वृषा त्वा वृषणम् हुवे वज्रिम् चित्राभिरोतिभिः। वृषन्निन्द्र वृषभिर्वृत्रहन्तम ऋजीषे वज्रे वृषभस्तुराषाट् राजा वृत्रः सोमपावा युक्त्वा हरिभ्यामुपयासदर्वाङ्माद्यन्दिने सवने मत्सरिन्द्राः यत्त्वा सूर्यस्वर्भानुस्तमसा विद्यदासुरः अक्षेत्रविद्यथा मुग्धो भुवनान्यदीधयुः स्वर्भानो रथयदिन्द्रमाया अवो दिवो वर्तमाना अवाहन् गूढम् सूर्यन्तमसा पौरतेन तुरीयेण ब्रह्मणा विन्ददत्रेः मामिमन्त वसन्तमत्र इरस्याद्रुग्धो भियसानिगारीत् त्वम् मित्रो असि सत्यराधास्तौ मेहावतम् वरुणश्च राजा ग्राव्णो ब्रह्मायुजानः स पर्यङ्गीरिणा देवान्नमसोपशिक्षन् अत्रिः सूर्यस्य दिवि चक्षुराधा स्वर्भानोरपमाया अगुक्षत् यम् वै सूर्यम् स्वर्भानुस्तमसा विद्यदासुरः अत्र यस्तमन्वविन्दन्नह्या अन्ये अशक्नुवन् को नु वाम् मित्रावरुणावृतायम् दिवो वा महः पार्थिवस्य वादे ऋतस्य वा सदसित्रासीथान्नो यज्ञायते वा पशुषो न वाजान् तेनो मित्रो वरुणो अर्यमायुरिन्द्ररुभुक्षा मरुतो जुषन्त नमोभिर्वाये दधते सुवृत्तिम् स्तोमम् रुद्राय मीढुषे सजोषाः आवाय्येष्ठाश्विनाहुवध्यैवातस्य पद्मन्द्रथ्यस्य पुष्टौ उत वा दिवो असुराय मन्मप्रान्धांसि भयज्यवे भरध्वम् प्रसक्षणो दिव्यः कण्वहोतात्रितो दिवः सजोषा वातो अग्निः पूषा भगः प्रभृथे विश्वभोजा आजिन्न जग्मुराश्वश्वतमाः प्रवो रजीयुक्ताश्वम् भरध्वम् राज एषेव सेदधीतधीः उषेव एवैरौषिजस्य होता एव एवामरुतस्तुराणाम् प्रवो वायुम् रथयुजम् कृणुध्वम् प्रदेवम् विप्रम् वनितारमर्कैः इषुध्यवरतसापः पुरन्धेर्वस्वेर्नो अत्र पत्नीराधियेधोः उपव एषे वन्द्येभिः शोषैः प्रजह्वे दिवश्चितयद्भिरर्कैः उषासा विदुषेव विश्वमाः आवहतो मर्त्याय यज्ञम् अभिवो अर्चे पोष्यावतो नृन्वास्तोष्पतिम् त्वष्टारम्रराणः धन्याः सजोषाधिषणा नमोभिर्वनस्पतीङ्रोषधीराय एषे तुजेन स्तने पर्वताः सन्तु स्वैतवो ये वसवो न वीराः अनिताप्यो यजतः सदा नो वर्धान्नः शंसन्नर्यो अभिष्टौ कृष्णो अस्तोषि भूम्यस्य गर्भम् त्रितो न पातमपाम् सुवृत्ति प्रणीते अग्निरेतरेण शोषैः शोचिष्केशो निरिणातिवना कथामहे रुद्रियाय ब्रवामकद्राये चिकितुषे भगाय आप ओषधेरुतनो वन्तु द्यौर्वना गिरयो वृक्षकेशाः शृणोतु न ऊर्जाम्बतिर्गिरः स नभस्तरीयाङ्गिशिरः परिज्मा शृण्वन्तापः पुरो न शुभ्राः परिसृचो बृहाणस्याद्रेः विदाचिन्नु महान्तो येव एव ब्रवामदस्मावार्यम् दधानाः वयश्च न शुभ्रा आवयन्ति क्षुभामर्तमनुयतम् वधस्नैः आदैव्यानि पार्थिवानि जन्मापश्चाच्छासुमखाय वोचम् वर्धन्तान्द्यावो गिरश्चन्द्राग्रा उदावर्धन्तामभिषाता अर्णाः पदे पदे मे जरिमालिधायिवरोत्रे वा शक्राया पायुभिश्च सिषक्तु माता महीरसा नस्मत्सूरिभिर्रुजुहस्तरुजुवनीः कथादा आशे मनमसा सुदानो ने भया मरुतो अच्छोक्तौ प्रश्रवसो मरुतो अच्छोक्तौ मानो हिर्बुद्ध्यो ऋषेधादस्माकम् भूदुपमातिवनीः इति चिन्नु प्रजायै पशुमत्यै देवासो वनते मर्त्यो वा देवासो वनते मर्त्यो वः। अत्रा शिवान् तन्वो धासिमस्या जराञ्चिन्मे निरतिर्जग्रसीत। ताम्बो देवाः सुमतिमूर्जयन्ते विषमश्यामवसवश्च सागोः। सा नः सुदानुर्मृळयन्ते देवे प्रतिद्रवन्ते सुविताय गम्याः। अभिन इळा यूथस्य मातास्मन्नदेभिरुर्वशी वा गृणातु। उर्वशी वा बृहद्दिवा गृणानाभ्योऽर्ण्वाना प्रभृतस्यायोः। सिषक्तु न ऊर्जव्यस्य पुष्टेः। प्रशन्तमावरुणन्देतिगीर्मित्रम् भगवदितिन्नो नमस्याः। पृषद्योनिः पञ्चहोता शृणोत्वतोऽर्तपन्था असुरो मयोभुः। प्रतिमे स्तोममदितिर्जगृभ्यात् सोनुन्न माता हृद्यम् सुषेवम्। ब्रह्म प्रियम् देवहितं यदस्त्यहम् मित्रे वरुणे जन्मयोभु। उदीरय कवितमङ्कवीनामुनत्तैनमभिमध्वा घृतेन। स नो वसूनि प्रयता हितानि चन्द्राणि देवः सविता सुवाति। समिन्द्रणो मनसा नेशिगोभिः संसूरिभिर्हरिवः स्वस्ति। सम्ब्रह्मणा देवहितं यदस्ति सन्देवानां सुमत्या यज्ञियानाम्। देवो भगः सविता रायो अंश इन्द्रो वृत्रस्य सञ्जितो धनानाम्। ऋभुक्षा वाज उत वा पुरन्धिरवन्तु नो अमृतासस्तुरासाः। मरुत्वतो अप्रतीतस्य जिष्णोरजोर्यतः प्रब्रवामा कृतानि। न ते पूर्वे मघवन्नापरासो न वीर्या अन्नोतनः कश्चनाप। उपस्त्वहि प्रथमम् रत्नधेयम् बृहस्पतिम् सवितारन्धनानाम्। यः शंसते स्तुवते शम्भविष्ठः पुरोवसुरागमज्जोहुवानम्। तवोतिभिः सजमाना अरिष्टा बृहस्पते मघवानः सुवीराः। ये अश्वदा उत वासन्ति गोदा ये वस्त्रदाः सुभगास्तेषु राजाः। विसर्माणम् कृणुहि वित्तमेषाम् ये भुञ्जते अपृणन्तो न उक्थैः। अपौरतान् प्रसवे वा वृधानान् ब्रह्मद्विषः सूर्याद्यावयस्व। य ओहते रक्षसो देववीतावचक्रेभिस्तम् मरुतो नियात। यो वश्यमीं शशमानस्य निन्दात्तुच्छ्यान् कामान् करते शिश्विदानः। तमुष्टु हि यस्विषुः सुधन्वायो विश्वस्य क्षयति भेषजस्य। यक्ष्वा महेशौ मनसाय रुद्रम् नमोभिर्देवमसुरन्दुवस्य। दमोनसो अपसो ये सुहस्ता वृष्णः पत्नीर्नद्यो बिभ्वरष्टाः। सरस्वते बृहद्दिवोतराकादशस्यन्तेर्वरिवस्यन्तु शुभ्राः। प्रसूमहेषु शरणाय मेधाङ्गिरम् भरे नव्यसेञ्जायमानाम्। य आहनादुहितुर्वक्षणासु रूपामिनानो अकृणोदिदन्नाः। प्रसुष्टुतिस्तनयन्तम् ब्रुवन्तमिळस्पतिम् जरितर्नो नमस्याः। यो अब्धिमाम् उदनिमाम् इयर्ति प्रविद्युता रोदसी उक्षमाणः। एष स्तोमो मारुतम् शर्धो अच्छा रुद्रस्य सूनोऽङ्र्युवन्योऽङ्गृदस्याः। कामो राजे हवते मा स्वस्त्युपस्तु हि पृषदश्वाम् अयासाः। प्रैषस्तोमः पृथिवीमन्तरिक्षम् वनस्पतीम् रोषधीराजे अश्याः। देवो देवः सुहवो भूतु मह्यम् मानो माता पृथिवी दुर्मतौ धात्। पुरौ देवा अनिबाधे स्याम। समश्विनो रभसा नूतनेन मयो भुवा सुप्रणीति गमेम। आनो रयिम् वहतमोत वीराना विश्वान्यमृता सौभगानि। आधेन वः पयसा तूर्ण्यर्था अमर्धन्तेरुपनोयन्तु मध्वा। महोराजे बृहते सप्त विप्रो मयो भुवो जरिताजो हवीति। आसुष्टुते नमसा वर्तयध्यैद्या वाजाय पृथिवी अमृध्रे। पिता माता मधुवचा सुहसा भरे भरे नो यशसा वविष्टाम्। अध्वर्यवश्च कृवाम् सोमधो निप्रवायवे भरत चारु शुक्रम्। होते एव नः प्रथमः पाह्यस्य देवमध्वोररिमाते मदाय। दशक्षिपो युञ्जते बाहो अद्रिं सोमस्य जाशमितारा सुहस्ता। मध्वोरसम् सुगभस्तिर्गिरिष्ठाञ्जलिश्च तद्दुदुहे शुक्रमंशुः। असाविते जुजुषाणाय सोमः कृत्वे दक्षाय बृहते मदाय। हरेरथे सुदुरायोगे अर्वागिन्द्रप्रिया कृणुहि हूयमानः। आनो महीमरमतिम् सजोषाज्ञान् देवीम् नमसा रातहूयाम्। मधोर्मदाय बृहते मृतज्ञामाग्ने वह पथिभिर्देवयानैः। अञ्जन्तियम् प्रथयन्तो न विप्रावपावन्तन्नाग्निनातपन्तः। पितुर्न पुत्र उपसि प्रेष्ठ आघर्मो अग्निमृतयन्नसादि। अच्छा मही बृहते चन्तमागीर्दूतो न गन्त्वश्विना आहुवध्यैः। मयो भुवा सरथायातमर्वाग्गन्तम् निधिन्धुरमाणिर्ननाभिम्। पदव्यसो नम उक्तिम् दुरस्याहम् पूष्ण उत वायोरदीक्षि। या राधसा चोदिता रामतीनाम् या वाजस्य द्रविणोदा उतत्मन्। आनामभिर्मरुतो वक्षि विश्वानारूपेभिर्जातवेदो हुवानः। यज्ञम् गिरो जरितुः सुष्ठुतिम् च विश्वे गन्तमरुतो विश्वभूति। आनो दिवो बृहतः पर्वतादा सरस्वती यजता गन्तु यज्ञम्। हवम् देवी जुजुषाणा घृताची शग्मान्नो वाचमुशती शृणोतु। आवेधसन्नीलपृष्ठम् बृहन्तम् बृहस्पतिम् सदने सादयध्वम्। सादद्यो निन्दम आदे दिवाम् संहिरण्यवर्णमरुषम् सपेम। आधर्णसिर्बृहद्दिवोरराणो विश्वेभिर्गन्तोमभिर्हुवानः। ज्ञावसान ओषधीरवृध्रस्त्रिधातु शृङ्गो वृषभो वयोधाः। मातुष्पदे परमे शुक्र आयोर्विपन्यवो रास्पिरासो अग्मन्। सुषेव्यन्नमसा रातहव्याः शिशुम् मृजन्त्यायवो न वासे। बृहद्वयो बृहते तुभ्यमग्नेति याजुरो मिथुनासः सचन्त। देवो देवः सुहवो भूतु मह्यम् मानो माता पृथिवी दुर्मतौ धात्। उरौ देवा अनिबाधे स्याम। समश्विनोरवसा नूतनेन मयो भुवा सुप्रणीतीगमेम। आनो रयिम् वहतवोत वीराना विश्वान्यमृता सौभगानि। तम् प्रत्नथा पूर्वथा विश्वथेमथा ज्येष्ठतातिम् बर्हिषदम् स्वर्विदम्। प्रतीचीनम् वृजनम् दोहसे गिराशुञ्जयन्तमनुया सुवर्धसे। श्रिये सुदृशीरुपरस्य या स्वर्विरोचमानः ककुभामचोदते। सुगोपा असि नदभाय सुक्रतो परो मायाभिरृत आसनामते। अत्यम् हविः स च ते सच्च धातु चारिष्टगातुः सहोता सहोभरीः। प्रसरस्राणो अनुबर्हिर्वृषा शिशुर्मध्ये युवाजरो विसृहाहितः। प्रभ एते सुयुजो यामन्निष्टये नीचीरमुष्मै यम्यऋता वृधाः। सुयन्तुभिः सर्वशासैरभीषुभिः कृभिर्नामानि प्रवणे मुषायति। सञ्जर्भुराणस्तरुभिः सुते गृभम् मयाकिनम् चित्तगर्भासु सुस्वरोः। धारवाकेष्वजुगाथ शोभसे वर्धस्वपत्नीरभिजीवो अध्वरे। यादृगेव ददृशे तादृगुच्यते सञ्छायया दधिरे सिद्धयाप्स्वा। महीमस्मभ्यमुरुषामुरुज्रयो बृहत्सुवीरमनपच्युतम् सहाः। वेत्यग्रुर्जनिवान् वा अतिस्पृधः समर्यता मनसा सूर्यः कविः। घ्रम् संरक्षन्तम् परिविश्वतो गयमस्माकम् शर्म वनवत्स्वावसुः। ज्यायाम् समस्य यतुनस्य केतुन ऋषिस्वरम् चरति यासु नामते। यादृश्मिन्धायितमपस्य या विदद्य उस्वयम् वहते सो अरङ्करत्। समुद्रासामवतस्थे अग्रिमा नरिष्यति समनं यस्मिन्नायता। अत्रानहार्दिक्रवणस्य रेजते यत्रा मतिर्विद्यते पूतबन्धने। स हि क्षत्रस्य मनसस्य चित्तिभिरेवापदस्य यजतस्य सध्वेः। अवत्सारस्य स्पृणवामरण्वभिश्रविष्ठम् वाजम् विदुषा चिदर्ध्यम्। श्येन आसामदितिः कक्ष्यो ओमदो विश्ववारस्य यजतस्य माजिनाः। समन्यमन्यमर्थयन्त्येतवे विदुर्विषाणम् परिपानमन्ति ते। सदा वृणो यजतो विद्विषो वधेर्बाहुवृत्तश्रुतवित्तर्यो वः उभासवरा प्रत्येति भाति च यदीङ्गणम् भजते सुप्रजावभिः। सुतम्भरो यजमानस्य सत्पतिर्विश्वा आसामोधः स धियामुदञ्चनः। भरद्धेनो रसवच्छिश्रियेपयोऽनुब्रुवाणो अध्येति न स्वपन्। यो जागारतमृतः कामयन्ते यो जागारतमुसामानियन्ते। यो जागारतमयम् सोम आहतवाहमस्मि सख्येऽन्योकाः। अग्निर्जागारतमृतः कामयन्ते अग्निर्जागारतमुसामानियन्ते। अग्निर्जागारतमयम् सोम आहतवाहमस्मि सख्येऽन्योकाः। जागर्षित्वम् भुवने जातवेदो जागर्षि यत्र यजते हविष्मान्। इदम् हविश्रद्दधानो जुहोमितेन पासि गुह्यन्नाम गोनाम्। विदादिवो विश्यन्नद्रिमुक्थैरायत्या उषसो अर्चिनो गोः। अपावृतौ व्रजनेरुत्स्वर्गाद्विदुरो मानुषेर्देव आवः। विसूर्यो अमतिन्न श्रियम् सादोर्वाद्गवाम् माता जानतीगात्। धन्वर्णसो नद्या अखादो अर्णास्थूणे एव सुमिता दृंहतद्योः। अस्मा उक्थाय पर्वतस्य गर्भो महीनाञ्जनुषे पूर्व्याय। विपर्वतो जिहीत साधतद्यौराविवासन्तो दशयन्त भूमा। सूक्तेभिर्वो वचोभिर्देवजुष्टैरिन्द्रान्वा अग्ने अवसे हुवध्यै। उक्थेभिर्हिष्मा कवयः सुयज्ञा आविवासन्तो मरुतो यजन्ते। एतोऽन्वा अद्य सुध्यो भवामप्रदुच्छनामिनवामावरीयः। आरे द्वेषांसि सनुतर्दधा मायामप्राञ्चो यजमानमच्छा। एताधियम् गृणवामासखायोपया माताम् गृणुतौ व्रजङ्गोः। यजामनुर्विशिशिप्रञ्जिगाय यया वणिग्वङ्कुरा पापुरेषम्। अनो तत्र हस्तयतो अद्रिरार्चन्येन दशमासो नवग्वाः। ऋतंयते सरमागाविन्दद्विश्वानि सत्याङ्गिराश्चकार। विश्वे अस्याव्युषिमाहिनायाः संयद्गोभिरङ्गिरसो नवन्त। उत्स आसाम् परमे सधस्थ ऋतस्य पथा सरमाविदद्गाः। आसूर्यो यातु सप्ताश्वः क्षेत्रं यदस्योर्वियादीर्घयाथे। रघुष्येनः पतयदन्धो अच्छायुवा कविर्दीदयद्गोषु गच्छन्। आसूर्यो अरुहच्छुक्रमर्णो युक्तयद्धरितो वीतपृष्ठाः। उद्नाननावमनयन्त धीरा आशृण्वतीरापो अर्वागतिष्ठन्। धियम् वो अप्सुदधिषे स्वर्षाञ्ययातरन्दशमासो नवग्वाः। अयाधियास्यामदेव गोपा अयाधिया तुतुर्यामात्यम्हाः। हयो न विद्वाम् अयुजि स्वयम् धुरिताम् वहामि प्रतरणेव वस्युवम्। नास्यावश्मि विमुचन्नावृतम् पुनर्विद्वान् पथः पुर एतरुजुनेषति। अग्न इन्द्रवरुणमित्रदेवाः श्रद्धः प्रयन्तमारुतोत विष्णो। उभाना सत्या रुद्रो अधग्नाः पूषा भगः सरस्वते जुषन्त। इन्द्राग्ने मित्रावरुणादितिम् स्वः पृथिवीन्द्याम् मरुतः पर्वताम् अपः। हुवे विष्णुम् भूषणम् ब्रह्मणस्पतिम् भगन्नुशंसम् सवितारमूतये। उत नो विष्णुरुतवातो अस्रिधो द्रविणोदा उत सोमो मयस्करत्। उत ऋभव उत रायेनो अश्विनो तत्पष्टोत विभ्वानुमंसते। उत त्यन्नो मारुतम् श्रद्ध आगमद्दिविक्षयम् यजतम् बर्हिरासते। बृहस्पतिः शर्म पूषोतनो यमद्वरूथ्याम् वरुणो मित्रो अर्णयमा। उत त्येनः पर्वतासः सुशस्तयः सुदीतयो नद्या अस्त्रामणे भुवन्। भगो विभक्ता शवसा वसागमदुरुव्य च अदितिश्रोतु मेहवम्। देवानाम् पत्नीरुषतीरवन्तु नः प्रावन्तु नस्तु जयेवाजसातये। याः पार्थिवासो या अपामपि व्रते तानो देवी सुहवाः शर्म यच्छत। उतग्नाव्यन्तु देवपत्नीरिन्द्राण्या अग्नाय्यश्विनीराट्। आरोदसी वरुणानि शृणोतु यन्तु देवीर्यतुर्जनीनाम्। इति चतुर्थाष्टके द्वितीयोऽध्यायः।